दानो प्रगवो न भीमो गणागणः चोगुणशैगुणीनां मातङ्गन्दनो निम्के कवीरहासतगुन्देना चेत्साकमिन्द्रहासङ्गन्दनेना निमिकेन जिष्णुनाजित्पालेन दस्योनेन जय ततस्तातमञ्जितो नायकुवते नटनाथैकुवते धनिकाङ्गि प्रतितकुंसिष्टाते दैन्द्रो गुणेनाथकुंसिष्टाजितो मवाबाहुतदुराधन्नमा प्रतीताभिरस्ताभिरस्पते परिधीयार्ते दृक्षुवामित्रां कुपादमानाः प्रपञ्चन्तेनाः प्रणोजिता चन्दस्माकमेधवितारदानाम्मा बालविघ्नेस्तविरः प्रवीरः दैत्वान्वाजितैमानग्रहः विवीरो विद्वातौ च जयत्रमेन्दसमष्टगोपिता गोत्रविदं गोविदं मुजबाहुं जयन्तमुजब्रह्मणन्दमोजतायिमपुंसजाता अनवीरसमुद्रगुंसकायो नतगुंगवदं मा विगोत्राणि दयताकामानोदेवपीराहस्तमनिरिन्द्रादिशिवनाः प्रत्नाकालैर्योत् माघपुंसेनावतुभ्यस्तु इन्द्रासन्नेताभ्यर्दक्षिणाजिन्नाः पुरयततो महादेवतेनां भञ्जतेनां जयन्तेनां मृतो जन्तु ब्रह्मा इन्द्रस्य विष्णु वरुणस्य राग्न्यादित्यानां मत्ताकुं तत् ब्रह्मा महामनतां भुवनजीवानां भोगो देवानां जयतां दत्तातावतरिगमगुणाजिदान्तवानां मामकानां मनाकुन्ति उद्भृतां पाजिनां पाजिनादानां जयतां जयन्तु घोकात्माकमिन्द्रासमुदे कुदजयकस्माकं जायिकवता जयन्तु अस्माकं वीरावतरे भवन्तस्मान् देवावतावे भूमिकाञ्चितं शिरो भयन्ति क्रियाणाङ्गा नगरे परे हि अग्निलोकैरन्धेनां त्रातमदातन्तां मावतिष्ठा परापततर्भ्ये ब्रह्मतकुंसिते गच्छामि तान् प्रपदस्य मामीघां कञ्चनोचिकाः प्रेता जयतानेन्द्रो वातमजो गुरावा